महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम्। अक्षंतल वेसी नमस्कारं चेयंడి। हरिः ओम देवीं वाचमजनयं तदेवहस्तां विश्वरूपाः सभवदन्ते सानामग्रेशमोजं गहाना नर्वागस्मानपसुष्टदहितो अयं मुहूर्तश्च मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां ये ग्रहाः अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। ओम यस्यो नाम रूपाभ्यां या देवी सर्वमंगला तयो संसर्गोंसां सर्वतो जयमङ्गलां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदैवं बुद्ध्याबलं वयं तु देवा लक्ष्मीपते ते ग्रीवं स्मराम्यः। तत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रेयजार्भधरध्रुवाणि धर्मधर्ममा ते सकल कल्याणी भाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरे। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषावृतस्था भगवान् मङ्गलायतनमाळे लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्द्रवरस्यावाभवयस्तो जनार्दनः पदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते। గణపతి మీద అక్షంతలు వేసి స్వామివారికి ఘనంగా నమస్కారం చేయండి. ఓం శ్రీధమర్థదం ఆనందకందలం సహసేవితం భజేహం లోకకర్తారం విశ్వకర్మాణమవ్యయ